सन्त्रासय अर्क स्तम्भय स्तम्भय गरुड पक्षपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपादय परिपादय शैलकाननमहि मर्दय मर्दय मुख उत्पाटयोत्पाटय पात्रं पूरय पूरय भूतं भविष्यं यत्सर्वं कथय कथय कृन्त कृन्त दह दह पच पच मथ मथ प्रमथ प्रमथ भर्भर भर्भर ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटयोच्चाटय विष्णुचक्रेण वरुणपासेन इन्द्रवज्।